गणपतये नमः। श्री गणपति अष्टोत्तर शतनाम स्तोत्रं ध्यानम् ओंकार सन्निभमिभानन बिंदुभालं मुक्ताग्रबिंदुममलद्युतिमेकदन्तं लंबोदरं कलचतुर्भुजमादिदेवं ध्यायेन् महागणपतिं मतिसिद्धिकांतं स्तोत्रं। ॐ गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो धूर्जयो जयः स्वरूपः सर्वनेत्राधी वासो वीरासनाश्रयः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो भालचंद्रश्चतुर्भुजः शंभुतेजा यज्ञकायः सर्वात्मा सामब्रिंहितः कुलाचलांशो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकक्षिः पीनवक्षात् बृहद्भुजः पीनस्कन्दः कण्डुकण्ठो लम्बोष्ठो लम्बनाशिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरशूलि कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामनात्कामं मालिनी केलिलालितः अमोघसिद्धिराधार आधाराध्येयवर्जितः इन्दीवरतलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्माकर्मफलप्रदः कमण्डलुधरः कल्पः कपरदीकटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमनिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः परानन्दो धनदो धरणीधरः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मविप्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवस्य वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुरवनं हव्यकव्यभुक् स्वतन्त्रः सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थीतिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपा कामरूपः कामगतिर्विरदो द्वीपरक्षकः क्षेत्रादिपः क्षमा भरता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभो याज्ञिको याचकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितम् सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। श्रीगणेशपुराणे उपासनाखण्डे श्रीगणपत्यष्टोत्तर शतनामस्तोत्रम्।